ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथैकोनविंशोऽध्यायः। श्रीशुक उवाच इति वैरोचनेर्वाक्यं धर्मयुक्तं ससूनृतं निशम्य भगवान् प्रीतः प्रतिनन्देदमब्रवीत्। श्रीभगवानुवाच वचस्तवैतज्जनदेवसूनृतं कुलोचितं धर्मयुतं यशस्करं यस्य प्रमाणं भृगवः साम्पराये पितामहः कुलवृद्धः प्रशान्तः न हेतस्मिन् कुले कश्चिन् निःसत्त्वः कृपणः पुमान् प्रत्याख्याता प्रतिश्रुत्य यो वा दाता दुजातये न सन्ति तीर्थे युधि चार्थिनार्थिताः पराङ्मुखाये त्वमनस्विनो नृपाः युष्मत्कुले यद्यशसा मलेन प्रहराद उद्भाति यथोडुपहखे यतो जातो हिरण्याक्षश्चरन्नेक इमां महीं प्रतिवीरं दिग्विजये न विन्दत गदायुधः यं विनिर्जित्य कृच्छ्रेण विष्णुः क्षमोद्धार आगतं नात्मानं जैनं मेने तद्वीर्यं भूर्यनुस्मरन् निशम्य तद्वधं भ्राता हिरण्यकशिपुः पुरा हन्तुं भ्रातृहनं क्रुद्धो जगामनिलयं हरेः तमायान्तं समालोक्य शूलपाणिं कृतान्तवत् चिन्तयामास कालज्ञो विष्णुर्मायाविनां वरः यतो यतोऽहं तत्रासौ मृत्युः प्राणभृतामिव अतोऽहमस्य हृदयं प्रवेक्ष्यामि पराग्दृशः एवं स निश्चेत्य रिपोः शरीर माधावतो निर्विविशे सुरेन्द्र श्वासानिलान्तर्हितसूक्ष्मदेहस्तत्प्राणरन्ध्रेण विविघ्नचेताः सतन्निकेतं परिमृश्य शून्यमपश्यमानः कुपितो ननाद क्ष्मां द्यां दिशः खं विवरान् समुद्रान् विष्णुं विचिन्वन्न ददर्श वीरः अपश्यन्निति होवाच मयान्विष्टमिदं जगत् भ्रात्र्या मे गतो नूनं यतो नावर्तते पुमान् वैरानुबन्धयेतावा नामृत्योरिह देहिनाम् अज्ञानप्रभवो मन्युरहं मानोपबृंहितः पिता प्रहरादपुत्रस्ते तद्विद्वान् द्विजवत्सलः स्वमायुर्द्विजलिङ्गेभ्यो देवेभ्यो दात्सयाचितः भवानाचरितान् धर्मा नास्थितो गृहमेधिभिः ब्राह्मणैः पूर्वजैः शूरैरन्यैश्चोद्दामकीर्तिभिः तस्मात् त्वत्तो महीमीषत् वृणेऽहं वरदर्शभात् पदानि त्रीणि दैत्येन्द्र संमितानि पदा मम नान्यत्ते कामये राजन् वदान्याज्जगदीश्वरात् नैनः प्राप्नोति वै विद्वान् यावदर्थप्रतिग्रहः। बलिरुवाच
अहो ब्राह्मणदायाद वाचस्ते वृद्धसम्मताः त्वं बालो बालिशमतिः स्वार्थं प्रत्यबुधो यथा मां वचोभिः समाराध्य लोकानामेकमीश्वरं पदत्रयं वृणीते यो बुद्धिमान् द्विपदासु सम् न पुमान् मामुपव्रज्य भूयो याचितुमर्हति तस्माद् वृत्तिकरीं भूमिं वटोकामं प्रतीच्छ मे। श्रीभगवानुवाच यावन्तो विषयाः प्रेष्ठास्त्रिलोक्यामजितेन्द्रियं न शक्नुवन्ति ते सर्वे प्रतिपूरयितुं नृप। त्रिभिः क्रमैरसन्तुष्टो द्वीपेनापि न पूर्यते नववर्षसमेतेन सप्तद्वीपवरेच्छया सप्तद्वीपाधिपतयो नृपा वैन्यगयादयः अर्थैः कामैर्गता नान्तं तृष्णाया इति नः श्रुतम्। यदृच्छयोपपन्नेन सन्तुष्टो वर्तते सुखं न सन्तुष्टस्त्रिभिर्लोकैरजितात्मोपसादितैः पुंसोऽयं संसृतेर्हेतु रसन्तोषोऽर्थकामयोः यदृच्छयोपपन्नेन सन्तोषो मुक्तये स्मृतः। यदृच्छालाभतुष्टस्य तेजो विप्रस्य वर्धते तत्प्रशाम्यत्यसन्तोषा दम्भसेवासु सूक्ष्मणिः तस्मात् त्रीणि पदान्येव वृणे त्वदवरदर्शभात् एतावतैव सिद्धोऽहं वित्तं यावत् प्रयोजनम्। श्रीशुक उवाच इत्युक्तः सः सन्नाह वाञ्छातः प्रतिगृह्यतां वामनाय महीं दातुं जग्राह जलभाजनं विष्णवे क्ष्मां प्रदास्यन्त मुसना असुरेश्वरं जानश्चिकीर्षितं विष्णोः शिष्यं प्राह विदां वरः। शुक्र उवाच एष वैरोचने साक्षात् भगवान् विष्णुरव्ययः कश्यपाददितेर्जातो देवानां कार्यसाधकः प्रतिश्रुतं त्वयैतस्मै यदनर्थमजानता न साधु मन्ये दैत्यानां महानुपगतो नयः। एष ते स्थानमैश्वर्यं श्रियं तेजो यशः श्रुतं दास्यत्याच्छिद्य शक्राय मायामाणवको हरिः त्रिभिः क्रमैरिमान् लोकान् विश्वकायः क्रमिष्यति सर्वस्वं विष्णवे दत्त्वा मूढवर्तिष्यसे कथम्। क्रमतो गां पदैकेन द्वितीयेन दिवं विभोः खं च कायेन महता तार्तीयस्य कुतो गतिः निष्ठां ते नरके मन्ये ह्यप्रदातुः प्रतिश्रुतं प्रतिश्रुतस्य योनिशः प्रतिपादयितुं भवान्। न तद्दानं प्रशंसन्ति येन वृत्तिर्विपद्यते दानं यज्ञस्तपः कर्म लोके वृत्तिमतो यतः धर्माय यशसेर्थाय कामाय स्वजनाय च पंचधा विभजन वित्त मिहामुत्र च मोदते। अत्रापि बह्व्रीचैर्गीतं शृणु मे सुरसत्तमा सत्यमोमिति यत्प्रोक्तं यन्नेत्याहानृतं हि तत् सत्यं पुष्पफलं विद्या दात्मवृक्षस्य गीयते वृक्षे जीवति तन्नस्या दनृतं मूलमात्मनः।
तद् यथा वृक्ष उन्मूलः शुष्यत्युद्वर्तते चिरात् एवं नष्टा नृतः सद्य आत्मा शुष्येन्न संशयः परागरिक्तमपूर्णं वा अक्षरं यत्तदोमिति यत्किञ्चिदोमिति ब्रूयात् तेन रिच्येत वै पुमान् भिक्षवे सर्वमुङ्कुर्वन् नालं कामेन चात्मने अथैतत्पूर्णमभ्यात्मं यच्च नेत्यनृतं वचः सर्वं नेत्यनृतं ब्रूयात् स दुष्कीर्तिः श्वसन्मृतः स्त्रीषु नरमविवाहे च वृत्त्यर्थे प्राणसङ्कटे गोब्राह्मणार्थे हिंसायां नानृतं स्याज्जुगुप्सितम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे वामनप्रादुर्भावे एकोनविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।